जै श्रीमन्नारायण् ओम अस्मत गुरुभ्यो नमः देवो नः शुभमातनोतु दशधा निर्वर्तयन् भूमिकां रङ्गेधामनि लब्धनिर्भररसैरध्यक्षितो भावुकैः యద్భావ పృథగ్విధేష్నుగుణాన్ భావాన్ స్వయం బిభ్రతిధర్ధర్మి విహరతే ఈ ఈరోజు శుక్రవారం శాంతి కొరకు పరశురాముని ప్రార్థన చేద్దాం క్రోధాగ్నిం జమదగ్నిపీడనభవం సందర్ప ఇష్యన్ క్రమాత్ अक्षत्रामिह सन्ततक्षय इमां तिसप्तकृत्व क्षितिं दत्त्वा कर्मणि दक्षिणां क्वचनता मास्कन्द्य सिन्धुं वसन् अब्रह्मण्यमपाकरोतु भगवान् आब्रह्मकीटं मुनिः ॐ श्रीभार्गवाय नमः ॐ श्रीभार्गवाय नमः श्री भार्गवाय नमः ओम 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 श्री भार्गवाय नमः श्री भार्गवाय नमः ओम श्री भार्गवाय श्री ईवाय नमः ओम श्री भार्गवाय ओम श्री भार्गवाय नमः ओम श्री भार्गवाय नमः ओम श्री भार्गवाय नमः ओम श्री भागवाय नमः दशावतार फलश्रुति विद्योदन्वति वेङ्कटेश्वरकवो जातं जगन्मङ्गलम् देवेशस्य दशावतारविषयं स्तोत्रं विवक्षे तयः वक्त्रे तस्य सरस्वती बहुमुखी भक्तिः परा मानसे शुद्धिः कापि तनो दिशासु दशसु